श्रीगुरुभ्यो नमः। श्रीसत्यनारायणाय नमः। अथ चतुर्थोऽध्यायः। सूत उवाच यात्रां तु कृतवान् साधुर्मङ्गलायनपूर्विकां ब्राह्मणेभ्यो धनं दत्त्वा तदा तु नगरं ययौ। कियद्दूरे गते साधौ सत्यनारायणः प्रभुः जिज्ञासां कृतवान् साधो किमस्ति तव नो स्थितं। ततो महाजनौ मत्तौ हेलया चाप्रहस्य वै कथं पृच्छसि भो दण्डिन् मुद्रां नेतुं किमच्छसि। लतापत्रादिकं चैव वर्तते तरणौ मम निष्ठुरं च वचः श्रुत्वा सत्यं भवतु ते वचः। एवमुक्त्वा गतः शीघ्रं दण्डी तस्य समीपतः। कियद्दूरे ततो गत्वा स्थितः सिन्धुसमीपतः। गते दण्डिनि साधुश्च कृतनित्यक्रियस्तदा उत्थितां तरणीं दृष्ट्वा विस्मयं परमं ययौ। दृष्ट्वा लतादिकं चैव मूर्छितो न्यपतद्भुवि लब्धसंज्ञो वणिक्पुत्रास्ततश्चिन्तान्वितोऽभवत्। तदा तु दुहितुः कान्तो वचनं चेदं ब्रवीत्। किमर्थं क्रियते शोकः शापो दत्तश्च दण्डिना। शक्यते तेन सर्वं हि कर्तुं चात्र न संशयः। अतस्तच्छरणं यामो वाञ्छितार्थो भविष्यति। जामातुर्वचनं श्रुत्वा तत्सकाशं गतस्तदा दृष्ट्वा च दण्डिनं भक्त्या नत्वा प्रोवाच सादरं। क्षमस्व चापराधं मे यदुक्तं तव सन्निधौ। एवं पुनः पुनर्नत्वा महाशोकाकुलो भवत्। प्रोवाच वचनं दण्डी विलपन्तं विलोक्य च मारोदीः शृणु मद्वाक्यं मम पूजा बहिर्मुखः। ममाज्ञया च दुर्बुद्धे लब्धं दुःखं मुहुर्मुहुः। तच्छ्रुत्वा भगवद्वाक्यं स्तुतिं कर्तुं समुद्यतः। साधुरुवाच त्वन्मायामोहिताः सर्वे ब्रह्माद्यास्त्रिदिवौकसः न जानन्ति गुणान् रूपं तवाश्चर्यमिदं प्रभो। मूढोऽहं त्वां कथं जाने मोहितस्तव मायया। प्रसीद पूजयिष्यामि यथा विभवविस्तरैः। पुरा वित्तं च तत्सर्वं त्राहि मां शरणागतं। श्रुत्वा भक्तियुतं वाक्यं परितुष्टो जनार्दनः वरं च वाञ्छितं दत्त्वा तत्रैवान्तर्दधे हरिः। ततो नावं समारुह्य दृष्ट्वा वित्तप्रपूरितां। कृपया सत्यदेवस्य सफलं वाञ्छितं मम इत्युक्त्वा स्वजनैः सार्धं पूजां कृत्वा यथाविधि। हर्षेण चाभवत्पूर्णः सत्यदेव प्रसादतः। नावं संयोजयत्नेन स्वदेशगमनं कृतं। साधुर्जामातरं प्राह पश्य रत्नपुरीं मम। दूतं च प्रेषयामास निजवित्यस्य रक्षकम्। ततोऽसौ नगरं गत्वा साधुभार्यां विलोक्य च प्रोवाच वाञ्छितं वाक्यं नत्वा बन्धाञ्जलिस्तदा। निकटे नगरस्यैव जामात्रा सहितो वणिक् आगतो बन्धुवर्गैश्च
वित्तैश्च बहुभिर्युतः श्रुत्वा दूतमुखाद्वाक्यं महाहर्षवते सति सत्यपूजां ततः कृत्वा प्रोवाच तनुजां प्रति व्रजामि शीघ्रमागच्छ साधु सन्दर्शनाय च इति मातृवचः श्रुत्वा व्रतं कृत्वा समाप्य च प्रसादं चापरित्यज्य गता सा पतिं प्रति तेन रुष्टः सत्यदेवो भर्तारं तरणीं तथा संहृत्य च धनैः सार्धं जले तस्यावमज्जयत् ततः कलावती कन्या नाविलोक्य निजं पतिं शोकेन महता तत्र रुदन्ती चापतद्भुवि दृष्ट्वा तथाविधां नावं कन्यां च बहु दुःखितां भीतेन मनसा साधो किमाश्चर्यमिदं भवेत् चिन्त्यमानाश्च ते सर्वे बभूवुस्तरिवाहकाः ततो लीलावती कन्यां दृष्ट्वा सा विह्वलाभवत् विरलापाति दुःखेन भर्तारं चेदं ब्रवीत् इदानीं नौकया सार्धं कथं सोऽभूदलक्षितः न जाने कस्य देवस्य हेलया चैव साहृता सत्यदेवस्य महात्म्यं ज्ञातुं वा केन शक्यते इत्युक्त्वा विरलापैव ततश्च स्वजनैः सह ततो लीलावती कन्यां क्रोडे कृत्वा रुरोधः ततः कलावती कन्या नष्टे स्वामिनि दुःखितः गृहीत्वा पादुके तस्यानुगन्तुं च मनोदधे कन्ययाश्चरितं दृष्ट्वा सभार्यः सज्जनो वणिक् अतिशोकेन सन्तप्तश्चिन्तयामास धर्मवित् हृतं वा सत्यदेवेन भ्रान्तोऽहं सत्यमायया सत्यपूजां करिष्यामि यथा विभवविस्तरैः इति सर्वान् समाहूय कथयित्वा मनोरथं नत्वा च दण्डवद्भूमौ सत्यदेवं पुनः पुनः ततस्तुष्टः सत्यदेवो दीनानां परिपालकः जगादवचनं चैनं कृपया भक्तवत्सलः त्यक्त्वा प्रसादं ते कन्या पतिं द्रष्टुं समागता अतो दृष्टो भवत्तस्याः कन्यकायाः पतिर्ध्रुवं गृहं गत्वा प्रसादं च भुक्त्वा सायाति चेत् पुनः लब्धभर्तिसुता साधो भविष्यति न संशयः कन्यका तादृशं वाक्यं श्रुत्वा गगनमण्डलात् क्षिप्रं तदा गृहं गत्वा प्रसादं च बुभोज सा पश्चात् सा पुनरागत्य ददर्श स्वजनं पतिं ततः कलावती कन्या जगाद पितरं प्रति इदानीं चागृहं याहि विलम्बं कुरुषे कथं तच्छ्रुत्वा कन्यका वाक्यं सन्तुष्टो भूद्वणिक्सुतः पूजनं सत्यदेवस्य कृत्वा विधिविधानतः धनैर्बन्धुगणैः सार्धं जगाम निजमन्दिरं पौर्णमास्यां च सङ्क्रान्तौ कृतवान् सत्यस्य पूजनम् इहलोके सुखं भुक्त्वा चान्ते सत्यपुरं ययौ। जय जय श्रीस्कन्दपुराणे रेवाखण्डे
श्रीसत्यनारायणव्रतकथायां चतुर्थोऽध्यायः। सत्यनारायण भगवान की जय।